नमस्काराः सुहृदः। सिद्धान्तकौमुद्याः भ्वादिप्रकरणपाठे अद्य षष्ट्यधिकशततमे भवतां श्रोतॄणां स्वागतमस्ति। विगते पाठे यमोपरिवेषणे इति गणसूत्रे परिवेषणे तु यमयति ब्राह्मणान् भोजयति इत्यर्थः। इत्येतावत् पर्यन्ता पंक्तिः व्याख्याता। उदाहरणम् अपि अस्य मित्वनिषेध गणसूत्रस्य प्रदत्तम् उदाहरणं। तत् उदाहरणं किं? यत्र निषेधः प्रवर्तते आयामयति, तत्र परिवेषण भिन्नः अर्थः वर्तते। दीर्घीकरोति, द्राघयति अथवा व्यापारयति इत्यर्थः। अतः परिवेषण भिन्ने अर्थे मित्वनिषेधः क्रियते यमो परिवेषणे इति गणसूत्रेण। मित्वाभावात् ह्रस्वो न भवति। निषेधस्य प्रत्युदाहरणं तु यमयति ब्राह्मणान् भोजयति इत्यर्थः। अत्र भोजना अर्थः वर्तते। परिवेषण शब्दस्य व्याख्यानम् अस्ति भोजन। भवन्तः भोजनं कुर्वन्तु इत्यर्थं भवतां सम्मुखे स्थापितेषु भोजनपात्रेषु भोज्यवस्तूनि स्थाप्यन्ते। अतः परिवेषणं भोजनार्थं प्रेरणं भवति। परिवेषणम् अर्थः अस्ति, अतः मित्वनिषेधो न भवति, किन्तु अमन्तत्वात् मित्वं भवत्येव। मित्वे सति उपधाह्रस्वे यमयति इति प्रयोगो भवति। ब्राह्मणान् यमयति अर्थात् भोजयति। अग्रे या पंक्तिरस्ति सा पूर्वस्मिन् पाठदिवसे न व्याख्याता समयस्य अपेक्षणात्। सा इदानीं व्याख्यातुं चेष्ट्यते। पंक्तिरस्ति पर्यवसितं नियमयन् इत्यादि तु नियमवत् शब्दात् तत्करोति तिणौ बोध्यम्। प्रश्नो भवति, यथा आयामयति इत्यत्र यमो परिवेषणे इति गणसूत्रेण मित्वनिषेधो जातः, तथैव पर्यवसितं नियमयन् अत्रापि नियमयन् इति प्रयोगे परिवेषणम् अर्थस्तु नास्ति। परिवेषण भिन्नः अर्थः अस्ति। अतः अपरिवेषणे अर्थे यमो परिवेषणे इति गणसूत्रेण मित्वनिषेधात् ह्रस्वेन न भवितव्यम्। कथं नियमयन् इत्यत्र ह्रस्वादेश विशिष्टः प्रयोगः। कीदृशः प्रयोगः स्यात्? नियामयन् इति। यथा आयामयति इत्यत्र न ह्रस्वः, तथैव नियमयन् इत्यत्रापि ह्रस्वो भवितुं नार्हति। नियामयन् इति प्रयोगेण भाव्यम्। अयं प्रश्नः अस्ति, कथं नियमयन् इति प्रयोगः जायते। प्रश्नस्य अस्य उत्तरं दत्तं, समाधानं कृतं ग्रन्थकृता आचार्येण। किं? नियमवत् शब्दात् तत्करोति तिणौ बोध्यम्। यथा पूर्वं प्रज्वालयति उन्नामयति इति प्रयोग विषये उक्तं, तथैव अत्रापि समाधानम् उच्यते। तत्रापि प्रश्नः आसीत्, प्रज्वालयति उन्नामयति इत्यत्र ह्रस्वः कथं न भवति? तत्र समाधानम् उक्तम् आसीत्। तत्र साक्षात् धातुपठितात्
मूल धातो हो ज्वल धातो हो नम धातोर्वा निच प्रत्ययो नास्ति अपितु भावे घई प्रज्वाल शब्दात् उन्नाम शब्दात् धात्वर्थे तत्करोति तदा चष्टे इति णौ रूपम साधितम। तथैव अत्रापि उच्यते नियमनम नियमः। नियमनम इत्यस्मिन् अर्थे भावे निपूर्वकात् यम धातोः अप प्रत्ययो भवति। प्रज्वालः उन्नामः इत्यत्र तु घञ् प्रत्ययः अस्ति, अत्र नियम शब्दे भावे अप प्रत्ययो वर्तते। अप्रत्यय विधायकं सूत्रमस्ति यमः स्वमुपनिविषु च। संपूर्वकात् उपपूर्वकात् निपूर्वकात् विपूर्वकात् यम धातोः भावे अप प्रत्ययो भवति। अनुबंध लोपे अ इति शिष्यते यम अ सम्मेलने यम नि इत्युपसर्ग योगे नियम शब्दो जायते। तस्मात् अप प्रत्ययान्तात् नियम शब्दात् मतु प्रत्ययो वर्तते तदस्यास्त्यस्मिन्निति मतुप इति तद्धितः मतु प्रत्ययो भवति। अनुबंध लोपे मत इति अवशिष्यते तर्हि किं जातं रूपं नियम मत। मतुपो मकारस्य वकारादेशो भवति मादुपधायाश्च मतोर्वोयवादिभ्यः। अदन्तात् नियम शब्दात् परस्य मतुपः मकारस्य वकारादेशे शब्दो जायते नियमवत्। इदं प्रातिपदिकं जातम्। तस्मात् नियमवत् इति प्रातिपदिकात् तत्करोति तदाचष्टे प्रातिपदिकात् धात्वर्थे बहुलमिष्ठवच्च इत्यनेन किं भवति धात्वर्थे णिच् प्रत्ययो भवति। इष्ठवद् भावात् भिन्न मतोर्लुक् इति मतुपो लुक् भवति। मतुपो लुकि कृते नियम इ इति जायते। नियम शब्दस्य अन्त्यस्य अकारस्य लोपे सम्मेलने नियमि इति ण्यन्तो धातुः जातः। तत्र णिचः णित्वेपि यम धातोः अकारस्य वृद्धिर्न भवति अल्लोपस्य स्थानिवद् भावेन उपधात्वा भावात्। अतः नियमि इति ण्यन्तात् धातोः लटि नियमयति इति प्रयोगः। लटः स्थाने शत्रादेशे शतुः षित्वात् शपि प्रत्यये शपि परतः नियमि इति धातोः अन्त्यस्य इकारस्य गुणे एकारे तस्य अयादेशे नियमयत् इति शत्रन्तं प्रातिपदिकम्। तस्मात् पुल्लिङ्गे प्रथमैकवचने सौ नियमयन् इति रूपं सिद्ध्यति। अवगता सिद्धिः नियमयन् इति प्रयोगस्य। अत्र नियामयन् इति रूपो रूपं न भवति। कथं न भवति यतो हि अत्र साक्षात् धातुपठितात् मूल धातोः यम इति धातोः णिच् प्रत्ययो नास्ति अपितु अप प्रत्ययान्तात् नियम शब्दात् मतुपि मत्वन्तात् नियमवत् शब्दात् धात्वर्थे णिचि तस्मिन् परतः इष्टवद् भावेन मतुपो लोपे टिलोपे नियमि इति धातोः नियमयन् इति प्रयोगः सिद्धः। टीकाकाराः बालमन्दोर्माकारादयः आहुः यत् शब्देन्दुशेखरे मत्वर्थे अच् प्रत्ययो विहितः। मत्वन्तात् न धात्वर्थे निच् किन्तु मत्वर्थे अच् प्रत्ययो भवति अर्ष आदिभ्योच् इति सूत्रेण।
यतो हि यदि मत्वन्तात् णिः विधीयते तर्हि णौ इष्टवद्भावेन मतुपो लोपे सति तदनन्तरं टेः अकारस्य लोपो न संभवति, अपितु तस्य अकारस्य अचो इणिति इति वृद्धौ आकारादेशे आदन्तत्वात् अर्तिर्हिरि ब्लि रि क्नुयि क्ष्माय्यातां पुङ्णौ इत्यनेन पुगागमे नियमापयति इति प्रयोगापत्तिः स्यात्। शतरि नियमापयन् इति रूपापत्तिः स्यात्। अतः नियमयन् इति प्रयोग साधुत्वार्थं आचार्येण मत्वर्थे अच् प्रत्ययो विहितः नियम शब्दात्। नियम शब्दात् अचि प्रत्यये नियम शब्दाकारस्य यस्येति च इति लोपे अच् प्रत्ययाकारेण सह संयोगे पुनः नियम इति प्रातिपदिकं सिद्ध्यति। तस्मात् अच् प्रत्ययान्तात् नियम इति प्रातिपदिकात् तत्करोति तदा चष्टे इति धात्वर्थे णिचि तस्मिन् परतः नियम शब्दाकारस्य इष्टवद्भावेन लोपे तिलोपेन अपहारे नियमि इति धातुः। अत्रापि यम धातोः यकारोत्तरस्य अकारस्य वृद्धिः णिचः णित्वेपि न संभवति। कथम्? अल्लोपस्य स्थानिबद्भावेन यकाराकारस्य उपधात्वाभावात्। अतः तस्मात् नियमि इति धातोः लटि नियमयति लटः स्थाने शत्रादेशे नियमयन् इति पुल्लिंगे प्रथमैकवचने सौ प्रयोगः। इष्ठनि यानि यानि कार्याणि भवन्ति तिलोपादीनि तानि कार्याणि इष्टवद् भावेन णिचि अपि भवन्ति। प्रातिपदिकात् धात्वर्थे बहुलम् इष्टवच्च। इष्टवद् भावेन इष्ठनि परे सति यानि कार्याणि भवन्ति तानि कार्याणि णिचि अपि भवन्ति। इष्ठनि यह टिलोपो भवति मतुपो लोपो भवति स टिलोपः मतुब् लोपः णिचि परतः अपि भवन्ति भवति। टिलोपो भवति भिन्नलुक् भवति मतुब् लुक् भवति। एवमेव इष्ठनि परे सति यानि कार्याणि संभवन्ति तानि सर्वाणि णिचि अपि इष्टवत्वात् अतिदेशेन भवन्ति। एवं च आचार्येण कौमुदी कृता अपि तथैव प्रकारान्तरेण प्रक्रिया भेदेन आचार्येण नागेश भट्ट महाशयेनापि रूपमिदं साधितं नियमयन् इति। एवं च पंक्तिरियं व्याख्यातं मन्ये भवद्भिः अधिगतं स्यात्। स्पष्टता अर्थे आयाता स्यात्। पर्यवसितं नियमयन् इत्यादि तु नियमवत् शब्दात् तत्करोति इति णौ बोध्यम्। अग्रे गणसूत्रमस्ति स्खदिरव परिभ्यां च। अत्रापि न कम्यमि चमाम इति गणसूत्रात् न इति पदम् अनुवर्तनीयम्। अनेनापि गणसूत्रेण मित्व निषेधः क्रियते। स्खदिः स्खद धातुः घटादौ पठितः पूर्वम् आगतः। स्खदिः धातुः स्खदने अर्थे स्खदनं विद्रावणं तत्र उल्लिखितं। घटादित्वात् घटादयो मितः इत्यनेन मित्वं प्राप्तं। तस्य प्राप्तस्य मित्वस्य निषेधः अनेन गणसूत्रेण क्रियते। स्खदिः अवपरिभ्यां च। अव इति उपसर्गात् परः परि इति उपसर्गाच्च परः
यह स्खद धातुः स मिन्न भवति। मित्वाभावात् ह्रस्वादेशो न भवति मितां ह्रस्वः इत्यनेन। अन्यस्मात् उपसर्गात् परश्चेत् मित् भवति। अनुपसर्गश्चेत् धातुः तदापि मित् भवति। केवलम् अव इति उपसर्गात् परि इति उपसर्गात् च परः स्खद धातुः मित् न भवति मिन्न इत्येव। अतः अवपूर्वकस्य परिपूर्वकस्य उदाहरणं दत्तं मित्व निषेधे कार्ये। अवस्खादयति परिस्खादयति स्खद धातोर णिचि णिचहणित्वात् धातोः उपधायाः अकारस्य अत उपधायाः इति वृद्धौ अव परि इति उपसर्ग योगे धातोः घटादित्वात् घटादयो मितः इत्यनेन मित्वे प्राप्ते मित् संज्ञायां जातायां ह्रस्वादेशस्य प्राप्तिर् भविष्यति। तन्निवारणार्थम् अनेन गणसूत्रेण स्खदिरव परिभ्यां च इत्यनेन मित्व निषेधः कृतः। यतो हि अत्र धातुः अवपूर्वकः परिपूर्वकश्च अस्ति। अतः मित्व निषेधे कृते मितां ह्रस्वः इति सूत्रं न प्रवर्तते, ह्रस्वादेशो न भवति। तस्मात् स्खादि इति धातोः लट् इति शपि स्खादयति इति प्रयोगः। अव इत्युपसर्गयोगात् अवस्खादयति, परि इत्युपसर्गयोगात् परिस्खादयति इति प्रयोगः। अनयोः प्रयोगयोः अव इति उपसर्गः पूर्वं वर्तते, परि इति उपसर्गः पूर्वं वर्तते। तस्मात् मित्वाभावात् ह्रस्वो न भवति। यदि अवपरिभ्यां भिन्नः उपसर्गः स्यात् तर्हि मित्वं स्यादेव। यथा प्रस्खदयति, अनुस्खदयति, अधिस्खदयति। अवपरि भिन्नात् उपसर्गात् परस्य तु मित्वं भवति। एवं अनुपसर्गस्यापि भवति। स्खदयति, स्खदयति विद्रावयति। अपावपरिभ्यः इति न्यासकारः, न्यासटीकाकारः अत्र गणसूत्रे अवपरिभ्याम् इति पदस्थाने अपावपरिभ्यः इति पदं पपाठ। तन्मते यथा अव इति परि इति उपसर्गात् परस्य स्खदेः मित्व निषेधो भवति, तथैव अप इति उपसर्गात् परस्यापि मित्व निषेधो भवति। अतः तन्मते मित्व निषेधे त्रीणि उदाहरणानि अपस्खादयति, अवस्खादयति, परिस्खादयति इति। स्वामी तु न कमीति नयम् उत्तरत्रिसूत्र्याम् अननुवर्त्य शमः अदर्शने इति चिच्छेद। यमस्तु अपरिवेशणे मित्वम् आह। तन्मते पर्यवसितं नियमयन् इत्यादि सम्यगेव। इदानीं मतान्तरं व्याख्यायते। स्वामी इति नामकः यः आचार्यः, सः आचार्यः एतद् ग्रन्थकार मत भिन्नतया व्याख्यां चकार उपर्युक्तानां त्रयाणां गणसूत्राणां। शम्भो दर्शने इति एकं, यमो परिवेशणे इति द्वितीयं, स्खदिरव परिभ्यां च इति तृतीयं। या इयं त्रिसूत्री वर्तते तस्याः व्याख्यानं यथा आचार्येण कौमुदी कृतं तथा तेन स्वामिना महोदयेन न कृतम्, अपितु विपरीततया कृतम्। द्वयोः व्याख्यानयोः किं वैपरीत्यं?
अत्र तु न कम्यमि च माम इति गणसूत्रात् न इति पदम अनुवर्त्य व्याख्यानं कृतं। शम्भो दर्शने इत्यनेन किं क्रियते? दर्शने अर्थे शम धातोः मित्व निषेधः क्रियते। यमो परिवेशने इत्यनेन किं क्रियते? अपरिवेशने अर्थे यम धातोः मित्व निषेधः क्रियते। स्खदि रव परिभ्यां च इत्यनेन किं क्रियते? अब पूर्वकस्य परिपूर्वकस्य स्खद धातोः मित्व निषेधः क्रियते। परंतु तद विपरीततया स्वामिना उक्तं यत् अस्यां त्रिसूत्र्यां न इति पदं न अनुवर्तनीयम्। न कम्यमि च माम इति सूत्रात् न इति पदं न अनुवर्त्यते स्वामी मते। अतः शमो दर्शने यमो परिवेशने स्खदिरव परिभ्यां च इति त्रिभिरपि सूत्रैः किं क्रियते? मित्वमेव क्रियते नियम विधिना। मित्वमेव विधीयते, निषेधो न विधीयते। न इति पदस्य अनुवृत्तिः स्यात् तदा मित्व निषेधः स्यात्। स्वामी मते न इति पदस्य अनुवृत्तिः नास्ति एषु त्रिषु अपि सूत्रेषु। तर्हि शमो दर्शने इति सूत्रस्य अर्थः भवति शम धातुः दर्शने अर्थे अदर्शने अर्थे तेन पदच्छेदः भिन्न रूपेण कृतः। अस्माभिः पदच्छेदः क्रियते शमः दर्शने, तेन पदच्छेदः कृतः शमः अदर्शने। अर्थात शम धातुः अदर्शने अर्थे मित भवति। शमः मित्वं तु प्राप्तमेव, पुनः अनेन मित्वं किमर्थं विधीयते? नियमार्थम इदं गणसूत्रम इति तस्य मतम्। कः नियमः? शम धातुः यदि मित भवति तर्हि अदर्शने एव मित भवति। तन्मते अदर्शने इति छेदः अस्ति। जब शमः अदर्शने, शम धातुः अमन्तत्वात् मित यदि भवति तर्हि अदर्शने एव भवति, न तु दर्शने। दर्शने मिन्न भवति। एवं प्रकारेण शमो दर्शने इति सूत्र विषये अर्थस्य पर्यवसानम् एतत् ग्रन्थकृन् मते अपि स्वामी मते अपि समानमेव। द्वयोः आचार्ययोः मते शमो दर्शने इति गणसूत्रे पदच्छेदे अंतरम् अस्ति, परंतु अर्थस्य पर्यवसाने किमपि अंतरं नास्ति। अस्माकं मते किम् अस्ति? शमः दर्शने मित न भवति। अमन्तत्वात् मित्वं प्राप्तं, परंतु दर्शने अर्थे तस्य मित्वस्य निषेधः कृतः। दर्शने अर्थे मित न भवति। निशामयति रूपं, रूपं पश्यति। दर्शनम अर्थः अस्ति, अतः मित्व निषेधः, मित्व निषेधात् ह्रस्वो न जातः। स्वामिना किं कृतं? शमः अदर्शने, शम धातुः यदि मिद भवति तर्हि अदर्शने एव मिद भवति, अर्थात दर्शने मित न भवति। तो समानः एव अर्थः फलितः। तन्मतेपि दर्शने अर्थे शम धातुः मित न भवति, अतः किम् उदाहरणं? निशामयति रूपम्। तथैव अस्माकं मते दर्शन भिन्ने अर्थे शम धातुः मित भवति। निशमय्य, निशमय्य इत्यत्र दर्शन भिन्नम अर्थः अस्ति श्रवणं, तत्र अर्थे मित भवति शम धातुः, मित्वात् ह्रस्वादेशो जातः। तन्मतेपि स्वामी मतेपि अदर्शने एव अर्थे मित भवति। अदर्शनम अर्थः अस्ति श्रवणं, तस्मिन् अर्थे मित्वं जातम्, अतः तन्मतेपि निशमय्य इति उदाहरणं मित्वस्य। अर्थे भेदो न जातः।
पर्यवसानतया अर्थः अपि समानः, उदाहरणानि अपि समानानि, प्रत्युदाहरणानि अपि समानानि द्वयोः आचार्ययोः मते। भेदः जातः सूत्रे पदच्छेदस्य। अस्माकं मते शमो दर्शने इति निषेधः, तन्मते शमो दर्शने शमः अदर्शने इति नियम विधिः। एतावदेव अंतरम, अर्थस्य पर्यवसानं तु समानम् एव। द्वयोरपि मते दर्शने अर्थे मित् न भवति, अदर्शने अर्थे मित् भवति इति। परन्तु अग्रिमे ये द्वे सूत्रे यमो परिवेशने यमः अपरिवेशने किंच स्खदिरव परिभ्यां च तत्र अस्माकं मते यानि उदाहरणानि तानि तन्मते प्रत्युदाहरणानि भविष्यन्ति। अस्माकं मते यानि प्रत्युदाहरणानि तानि तन्मते उदाहरणानि भविष्यन्ति। सर्वथैव वैपरीत्यं जायते अर्थे उदाहरण प्रत्युदाहरणयोश्च। तद् व्याख्यानाय कश्चन कालः अपेक्ष्यते। अद्य समयाभावात् अत्रैव भवतु पाठविरामः। अग्रिमे पाठे स्वामी मते यमो परिवेशने इत्यस्य कः अर्थः, कानि उदाहरणानि, किंच स्खदिरपरिभ्यां च इत्यस्य कः अर्थः, कानि उदाहरणानि इति अग्रिमे पाठे वक्ष्यते। अत्रैव भवतु विरामः। ओम शांति शांति शांति।